ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहमस्मि राजकुमारमिश्रः। अहं साम्प्रतं राष्ट्रियसंस्कृतसंस्थानेन सञ्चालिते हरियाणा संस्कृतविद्यापीठे आदर्शमहाविद्यालये हरियाणास्थे साहित्यविभागे सहायकाचार्यपदे कार्यरतोऽस्मि। मम्मटः चतुष्प्रकारतां प्रस्तुतेन पाठेन अर्थात् विगते पाठे मम्मटः साधितवान्, किन्तु रसस्य आधारभेदेन चतुष्प्रकारता या मम्मटेन साधिता वर्तते तस्याः चतुष्प्रकारतायाः वर्णनं तस्मिन् पाठे समग्ररूपेण न अभवत्। अतः साम्प्रतम् अयं पाठः भवतां समक्षम् आयाति। तदनन्तरम् इतोपि ध्वनेः विस्तारः वर्तते। मम्मटेन 51 भेदाः एव न तावत् गणिताः, इतोपि अधिका संख्या वर्तते ध्वनिप्रपञ्चस्य। अतः ध्वनेः यावन्तः भेदाः भवितुमर्हन्ति तावतः सर्वान् भेदान् भवन्तः एतेन पाठेन ज्ञास्यन्ति। पूर्वनिपातद्वारा रसव्यञ्जकता येषां दौर्बलमेव दुर्बलतया ते सम्मतास्तैरपि प्रायः केवलनीतिरीति शरणैः कार्यं किमूर्विस्वरैः येक्ष्मासक्र पुनः पराक्रमनयत् स्वीकार्यकान्तक्रमास्ते स्युर्नैव भवादृशास्त्रि जगति द्वित्रा पवित्रा वयं बलनयोभय विशिष्टा एव राजानः समर्थाः इत्यभिप्रेत्य कश्चित् कविः कञ्चित् राजानम् आह। येषां राज्ञां दौर्बलमेव बाहुबलमेव अस्ति एवकारेण नीतिव्यवच्छेदः ते राजानः दुर्बलतया निर्बलत्वेन सम्मताः नीतिज्ञानां वृद्धानां मते इति भावः। अथवा ते राजानः दुर्बलतया दुर्बलत्वेन हेतुना असम्मताः अप्रयोजकाः। अत्र ते सम्मता इति पदे अकारः अवग्रहरूपः प्रश्लिष्यते। ननु किं तर्हि केवल नीतिविद एव समीचीनाः? तैरपि उर्वीश्वरैः राजभिः किं कार्यं न किमपि इत्यर्थः। तैः कैः प्रायः बहुधा केवलं नीतिः राजधर्मादिशास्त्रं रीतिः तत्प्रतिपादितो वर्तनप्रकारः तन्मात्रशरणैः बलवता अन्येन राज्ञा तत्कालमेव तादृशस्य नीतिमात्रविदो राज्ञो दर्शनात् इति भावः। के तर्हि समीचीनाः? तत्राह हेक्ष्माशक्र पृथ्वीन्द्र ये पुनः ये तु पराक्रमनययोः पराक्रमनित्योः स्वीकार्येण कान्तः सुन्दरः क्रमः पूर्वं पराक्रमः ततः तदाच्छिन्नः एव नयः इत्याचारक्रमो येषां ते तर्हि तानेव राज्ञः त्वम् आश्रयस्व एतदर्थम् आह। ते तथाविधाः त्रिजगति भुवनत्रयेऽपि न स्युः, यदि वा स्युः द्वित्राः द्वौ वा त्रयो वा। तथापि सत्सु केवलं त्रिभुवने द्वित्रिषु दौर्बलनीतिपक्षधरेषु राजसु भवादृशा भवत्तुल्याः पवित्राः प्रशस्ता तु नैव सन्ति। अतः भूलोके त्वादृशः द्वितीयः असम्भावितः इति कारणात् त्वामेव आश्रये इति भावः। श्लोकेऽस्मिन् पूर्वनिपातः वर्तते येन प्रकृतस्य रसस्य अभिव्यक्तिर्जायते। अयं पूर्वनिपातः कथमस्ति इति अभ्यर्हितत्वरूपं प्राधान्यत्वं ममटो ब्रूते। अत्र पराक्रमस्य प्राधान्यम् अवगम्यते, इदं च प्राधान्यं पूर्वनिपाते नैव अवगम्यते। अयं भावः अत्र पराक्रमन इति स्थले अल्पाच्चतरम् इति पाणिनीसूत्रनिर्देशात् नयपदम् अल्परूपम्। अतः नयपदस्य प्रयोगः पराक्रमपदात् पूर्वं प्राप्तः आसीत्, किन्तु अव्यर्हितं च इति वार्तिकेन अल्पाच्चतरम् इति सूत्रस्थेन पूर्वनिपातः कृतः। स च पूर्वनिपातः पराक्रमस्य प्राधान्यरूपम् अभ्यर्हितत्वं द्योतयति। तथा च पराक्रमप्राधान्येन नयस्वीकारो राजोत्कर्षद्वारा राजविषयकरतिं पुष्णाति इति भावव्यङ्गम्। इत्थं भवद्भिः पूर्वनिपातेन कथं रसः व्यज्यते इत्यस्य उदाहरणं पठितं। केवलं निपातेनापि प्रकृतरसः प्रकृष्यते, यस्य उदाहरणं किञ्चिदग्रे भवन्तः पठिष्यन्ति। विभक्ति विशेष द्वारा रसव्यंजकता परघना ध्वनि धीर ध्वनुर्ध्वनिवृत्ति विधुरै अयोधि तव दिवसं दिवसे न तु नरप भवान युद्ध विधि सिद्ध साधुवाद पदम। हे नरप नृप धीराणां वीराणां वा यानि धनुषि तेषां ध्वनिं टंकार रूपं बिभर्ति तथा भूते
प्रघनाध्वनि प्रघनं युद्धं तदेव अध्वा मार्गः तस्मिन् समरक्षेत्रे तव भवतः विधुरैः शत्रुभिः दिवसम् अभिव्याप्य अयोध्युद्धमकारी निरन्तरं प्रहितम् इत्यर्थः। दिवसम् इत्यत्र कालाधुनुरत्यन्त संयोगे इति पाणिनिसूत्रेण अत्यन्त संयोगे द्वितीया। तव शत्रूणां युद्धेन न इष्टप्राप्तिः इत्यर्थः। तदपेक्षया भवान् तु दिवसेन विधिर्ब्रह्मा सिद्धाः देवयोनिविशेषाः तेषां विधिसिद्धानां साधुवादस्य पदं स्थानं यथा स्यात् तथा युद्धं कृतवान् इत्यर्थः। अत्र दिवसेन इत्यत्र अपवर्ग तृतीया इति पाणिनिसूत्रेण फलप्राप्तौ द्वितीयायामेव तृतीया विधानात्। तया च तृतीयया युद्धरूपक्रियया यत् फलं विजयः तत्प्राप्तिर्व्यज्यते तेन च राजविषयक भावप्रकर्षो व्यङ्ग्यः तद्दिद्वारा रसव्यञ्जकता। भूयो भूयः सविदनगरी रथया पर्यटन्तं दृष्ट्वा भवनबलभिः तुङ्गवातायनस्था साक्षात् कामं नवमिव रतिर्मालती माधवं यत् गाढोत्कण्ठा लुलितै रङ्गकैस्ताम्यतीति। मालती माधव प्रकरणे प्रथमे अंके कथितमेव नो मालती धात्र्या लवंगिकया इति चूर्णकम् उपन्यस्य कामन्दकी वचनमिदं। भवनस्य वासगृहस्य संबंधिनी या बलभिः उपरि तनमण्डपः तदीयम् अथवा भवनवलभिः गृहाच्छादन वक्रदारु तत्र तुंगम महत् उन्नतं च यत् वातायनं गवाक्ष तत्र स्थिता मालती तम नाम्नी नायिका भूयो वारं वारं सविधया अर्थात मालती तात गृह सन्निहितया नगरी संबंधी रथया राजमार्गेण पर्यटन्तम् इतस्ततो गच्छन्तं माधवं तन्नायकं नायकं रतिः कामभार्या नवम दाहान्तरम् उत्पन्नं कामं मदनमिव साक्षात् प्रत्यक्षं न तु चित्रादौ। तेन राज्ञोत्कट्यं दृष्ट्वा पुनः अवलोक्य गाढ़ा दृढ़ा उत्कंठा आकांक्षा औत्सुक्यं वा तया लुलितैः अतिखिन्नैः अतिम्लानैर्वा अतएव अंगकैः अनुकंप्यैः अंगैः ताम्यति ग्लायति। अत्र अनुकंपार्थक क स्वरूप तद्धित व्यंग्येन दुःख क्षमत्वानधिकारिणा सौकुमार्येण विप्रलम्भ परिपोष्यते। उपसर्गस्य रसव्यञ्जकता परिच्छेदातीतः सकलवचनानां विषयः पुनर्जन्मन्यस्मिन् अनुभवपथं यो न गतवान् विवेक प्रध्वंसादुपचित महामोह गहनो विकारः कोऽप्यन्तर् जडयति च तापं च कुरुते। मालती माधव प्रकरणे प्रथमे अंके मकरन्दं प्रति माधवस्य स्व अवस्था कथनमेतत्। कोऽपि विशिष्य अनिर्वचनीयः विकारः कामजो भावः मम अन्तःकरणं जडयति मोहयति विषय ग्राहि वृत्ति विषये स्तब्धं करोति इति भावः। स च कामजो विकारः तापं विरह संतापं च कुरुते अनिर्वचनीयत्वम् एव विशेषणैः उपपादयति। परिच्छेदः यत्ता विरामो वा तम् अतीतो अतिक्रान्तः तद्रहित तथा सकलानां वाचकलाक्षणिक व्यञ्जकानां वचनानां शब्दानाम् अभिषयः अगोचरः अभिधया लक्षणया व्यञ्जनया वापि शब्दैः निर्वक्तुम् अशक्यः इति भाव। तथा पुनरन्यदा कालान्तरे अस्मिन् जन्मनि अनुभवपथम् अनुभवविषयत्वं यो न गतवान् यो न प्राप्तः यो महामोहः सकलविषयाणाम् अज्ञानं विपरीतज्ञानं वा यत्र तादृशश्चासौ गहनश्च दुर्लङ्घ्यश्च। अत्रायं भाव यत् प्रध्वंसात् इति प्रशब्देन प्रकृत्यैकदेशेन विवेक समूलोन्मूलन रूपो प्रध्वंस प्रकर्षो द्योत्यते। उपसर्गाणाम् अवाचकत्वात् तेन मोह प्रकर्षः तेन च रागातिशयः तेनापि च माधवस्य विप्रलम्ब श्रृंगारः व्यङ्ग्यः। आनन्दवर्धनाचार्योऽपि स्वग्रन्थे उपसर्गेण रसव्यञ्जकतायाः ललितम् उदाहरणं प्रस्तौति तदपि भवतां पुरस्ताद् उपस्थाप्यते। निवाराः सुखगर्भकोटरमुख भ्रष्टास्तरूणामधः प्रस्निग्धाः क्वचिदुङ्गुदीफलविधः सूच्यन्त एवोपलाः विश्वासोपगमादभिन्नगतयः शब्दं सहन्ते मृगास्
तोयाधारपथाश्च वल्कलशिखा निःस्यन्दरेखाङ्किताः। अत्र राजा दुष्यन्तः स्वसारथिम् आश्रमस्य सीमा विविधैः हेतुभिः प्रारब्धा इति सूचयति। निवाराः सुखगर्भकोटरमुखभ्रष्टाः तरूणाम् अधः दृश्यन्ते, अतः निवाराणां केवलम् आश्रमे एव सुलभत्वात् इयम् आश्रमसीमा इवेति प्रतीयते। इंगुदीफलभिधः अतएव प्रस्निग्धाः उपलाः अत्र वर्तन्ते, अतः शिरसि तैललेपनाय ऋषय इत्थमेव तैलं निस्सारयन्ति, अतः आश्रमसीमा वर्तते इयम्। मार्गे मिलिताः मृगाः अस्मद्भयात् पूर्वं पलायमानाः अभवन्, किन्तु अस्मिन् स्थाने कृतप्रवेशात् मृगाः अस्मान् रथारूढान् विलोक्यापि न बिभ्यति, अतः विश्वासो वर्तते स्वजीवनरक्षणविषये एतेषामिति कारणात् आश्रमसीमा इयं वर्तते। वल्कलशिखा निस्यन्दरेखाङ्किताः तोयाधारपथाश्च वर्तन्ते, अतः आश्रमसीमा इयम्। अत्र प्रस्निग्धाः इत्यत्र प्र इत्युपसर्गेण उपलानां प्रकर्षेण स्निग्धत्वस्य प्रकर्षं द्योतयति। यद्यपि बहुषु स्थले एकेन सह अनेकेषाम् उपसर्गाणां प्रयोगः दोषावह, किन्तु विशिष्टेऽवसरे तादृशः कृतः प्रयोगोऽपि न दोषावह। प्रभ्रस्यत्युत्तरीयत्विषि तमसि समुद्वीक्ष्य बीता वितीन्द्रात् जन्तून् इत्यत्र एकत्रयोपसर्गद्वयस्य प्रयोगः येन रसप्रकर्षतां याति। निपातद्वारा रसव्यञ्जकता। कृतं च गर्वाभिमुखं मनस्त्वया किमन्यदेवं निहताश्च नो द्विषः तमांसि तिष्ठन्ति हि तावदंशुमान् न यावदायात्युदयाद्रिमौलिताम्। नृपं प्रति मन्त्रिणः उक्तिरियं, हे राजन्, त्वया मनः गर्वस्य अहङ्कारस्य अभिमुखं सम्मुखं न तु गर्वितमेव प्रत्युत कृतमेव, न अस्माकं द्विषः शत्रवो निहताः न तु निहनिष्यन्ते। एवं सति अन्यत् शस्त्रादिग्रहणं युद्धादिकं नित्यापि वा किम् अफलम् इत्यर्थः। तत्र व्यतिरेकेण धर्मेण दृष्टान्तम् आह। तमांसि तावत् तिष्ठन्ति यावत् अंशुमान् सूर्यः उदयाद्रेर्मौलितां शिखरोऽलङ्कारतां नायाति, तथा भूते तु तस्मिन् न तिष्ठन्तीति भावः। उदितसूर्यं विना उदयाद्रिरपि अमौलिजनवत् न शोभते, एतेन त्वां विनायं लोकोऽपि न शोभते इति ध्वनितम्। अत्र चकारेण मनोगर्वाभिमुखीकरणारिहननयोः प्राकरणिकयोः एककालत्वलक्षणैकधर्मसम्बद्धात् तुल्ययोगितालङ्कारः। वस्तुतस्तु मनः गर्वाभिमुखं कृतं च द्विषः निहताश्चेत् तुल्यकालमेव योगः सम्बन्धो ययोस्तौ तुल्ययोगिनौ तयोर्भावः तुल्ययोगिता। यथोक्तं लक्षणं मम्मटेन तुल्ययोगितायाः नियतानां सकृद्धर्म सा पुनस्तुल्ययोगिता। यत्र केवलं प्राकरणिकानामेव अथवा केवलं अप्राकरणिकानामेव एकधर्मसम्बन्धात् तुल्ययोगिता, अत्रापि द्वयोः प्राकरणिकोपात्तर्थयोः मनः गर्वाभिमुखं न कृतं च द्विषश्च निहताः समकालरूपयोगः सम्बन्धो व्यज्यते, येनात्र तुल्ययोगितालङ्कारः व्यज्यते। इयं तुल्ययोगिता च इति निपातेन द्योत्यते। इदानीं भवतां पुरस्तात् आनन्दवर्धनाचार्येण विश्वनाथेन च यदेकम् एव उदाहरणं प्रादर्शि तदपि भवतां विषयस्य अस्य इतोपि सारल्येन अवगमनाय प्रदर्श्यते। मुहुरङ्गुली संवृत्ताधरोष्ठं प्रतिषेधाक्षर विक्लवाभिरामं मुखमंस विवर्ति पक्ष्मलाक्ष्याः कथम् उन्नमितं न चुम्बितं तु। अत्र राज्ञो दुष्यन्तस्य रहस्यशकुन्तलायाः मुखस्य अचुम्बनात् उत्पन्नो भावो वर्णितो वर्तते। अत्र तु इति निपातस्य अनुतापव्यञ्जकत्वं। तु शब्दः पश्चात्तापसूचकः सन् तावन्मात्र परिचुम्बन लाभेनापि कृतकृत्यता स्यादिति ध्वन्यते, येन विप्रलम्भ श्रृंगारः प्रकर्षताम् एति। अनेक प्रत्यांश द्वारा रसव्यञ्जकता। रामोऽसौ भुवनेषु विक्रमगुणैः प्राप्तः प्रसिद्धिं परामस्मद्भाग्यविपर्ययात् यदि पुनः देवो न जानाति तं
वन्दी वैशयसांसि गायति मरुत् यस्यैकबाणाहति श्रेणीभूतविशालतालविवरोद्गीर्णैः स्वरैः सप्तभिः। राघवानन्दे रावणमुद्दिश्य विभीषणोक्तिरियं। रामः सकलभुवनजनमनोरमणः एतेन सर्वे तद्हितकारिणः इति व्यज्यते। असौ खरदूषणादिनिहन्त्रित्वेन प्रसिद्धः विलक्षणधैर्यगाम्भीर्यादिशाली च भावनया प्रत्यक्षायमाणश्च विक्रमगुणैः केवलं प्रसिद्धिं प्राप्तः इत्येवं कथनेन प्रसिद्धिः केवलं दोषेणापि यथा रावणस्य वर्तते केवलं गुणेनापि यथा रामस्य वर्तते भवितुम् अर्हतीति तन्निवृत्त्यर्थं न केवलं गुणैः अपि तु विक्रमजैः एतेन सीतादानस्य आवश्यकत्वं व्यज्यते। सापि प्रसिद्धिः न ग्रामे न नगरे नापि भुवने किन्तु भुवनेषु तेष्वपि न कृशां प्रत्युत परां तेनाज्ञात्वनिरासः। तमपि यत् देवो दिव्यज्ञानवानपि भवान् न जानाति तद् अस्माकं भाग्यविपर्यादेव अन्यथा विपरिणामादेव न तु त्वद्भाग्यविपर्यात्। त्रैलोक्यनाथ तादृशमहापुरुषहस्तेन मरणेऽपि मोक्षलक्ष्मीविलासलाभेन तस्यापि भाग्यफलत्वात् अस्माकं पुनः चिरकालजीवितानां त्वादृश प्रभु विपद्दर्शनात् त्वद्वियोगाच्च निरन्तर दुःखदावानलपच्यमानानां परं भाग्यविपर्ययः इति भावः। विक्रमगुणोदाहरणम् आह एष मरुत् वायुः बन्दी इव वैतालिक इव सप्तभिः स्वरैः यस्य रामस्य यशांसि गायति। कीदृशैः स्वरैः? एकबाणाहत्या जातानि यानि श्रेणीभूतविशालतालानां विवराणि रन्ध्राणि तैः उद्गीर्णाः प्रकाशिताः तैः तथा भूतैः स्वरैः इत्यर्थः। श्रीरामेण किल सुग्रीव प्रत्ययाय सप्ततालवृक्षाः एकबाणेन विभिन्नाः इति रामायणे उल्लिखितत्वात्। अत्र अनेक प्रकारक प्रत्ययांशपदेन रसव्यञ्जकता वर्तते। यथा असौ इत्यत्र सर्वनाम्ना, भुवनेषु इत्यत्र प्रातिपदिकेन, गुणैः इत्यत्र बहुवचनेन, तथैव अस्मद्भाग्यविपर्यात् इत्यत्र त्वत् मत् पदस्य अप्रयोगात् केवलम् अस्मत् शब्दप्रयोगेण सर्वेषाम् आक्षेपो भवतीति व्यङ्ग्यार्थावबोधो जायते। तेन वीररसः पुष्यते। इत्थम् अनेकपदांशैः वीररसस्य अभिव्यञ्जनायाः उदाहरणं प्रदर्शितं मम्मटानुसारं। तदनु अनेकप्रत्यांशैः शृङ्गाररसः कथं व्यज्यते इत्युदाहरणं मम्मटसम्मतं प्रदर्श्यते। अनेकपदांशैः शृङ्गाररसस्य व्यञ्जकता। तरुणमणि कलयति कलामनुमदन धनुर्भुवोः पठत्यग्रेः अधिवसति सकलललना मौलिमियं चकितहरिणनयना। इयम् एषा अचकितस्य भीतस्य हरिणस्य मृगस्य चले चञ्चले नयने इव नयने यस्या तथा भूता। अथवा चकितस्य हरिणस्य इव चले नयने यस्याः तथा भूता नायिका सकलललनानां मौलिम् अधिवसति सर्वसुन्दरी शिरसि तिष्ठतीति भावः। कस्मिन् सति तरुणमणि तारुण्ये कलां कटाक्ष विक्षेपादि उपचयरूपां कलयति शिक्षयति सति अर्थात नायिकायै अथवा तरुणमणि कलां उपचय वृद्धिं कलयति प्राप्तवती सति। पुनः कस्मिन् सति भ्रुवोरग्रे शिष्यभूते अनुमदनधनुः मदनधनुषः कामचापस्य गुरुभूतस्य समीपे पठति सति। अत्र चकित इत्यनेन चक्षुषोश्चाञ्चल्यातिशयो व्यज्यते। अत्र पदांशानां रसव्यञ्जकतां दर्शयामः। अत्र तरुणमणि स्थाने तत्पर्यायस्य तारुण्ये इत्यस्य प्रयोगः कर्तुं शक्यः आसीत्। तथापि कविना तथा न कृत्वा तरुणमणि प्रयोगः कृतः। एतादृशकारणमिदमेव यत् इमनिच् प्रत्ययप्रयोगेन पदे सुकुमारता प्रतीयते। अतः पदेन अनेन पदे नायिकायाः तारुण्येऽपि सुकुमारता विद्यते। अतः तारुण्येऽपि सौकुमार्यातिशयबोधनाय इमनिच् प्रत्ययप्रयोगः साभिप्रायः। इत्थमेवात्र अनुमदनधनुः इत्यस्य प्रयोगः कृतो वर्तते। अत्र अव्ययीभावसमासो वर्तते। अव्ययीभावसमासे पूर्वपदप्राधान्यं भवति, येन उत्तरपदरूपस्य मदनधनुषः अप्रधानतायाः प्रकाशनात् भ्रूलताग्रे वशीकरणसामर्थ्यातिशयस्य अव्यक्तिर्जायते। इत्थमेव मौलिम् अधिवसति पदेन नायिका सौन्दर्यातिशयः अभिव्यज्यते। मौलो वसति इति कथनात् एकदेशे आधारतायाः संभवादपि सकलललनानां व्याप्तिः न सूच्यते। अतोऽत्र इमनिचा कर्मभक्त्या
अव्ययीभाव समासेन च काव्ये विशेष चमत्कृतिः आगच्छति। अत एतेषां पदानां रसव्यञ्जकता वर्तते। क्वचिदेकत्रैव अनेकपदांशानां सत्त्वात् रसः अभिव्यज्यते। तथोदाहरणम् आनन्दवर्धनाचार्योऽपि दर्शयति। न्यक्कारो ह्ययमेव मे यदरयस्तत्राप्यसौ तापसः सोऽप्यत्रैव निहन्ति राक्षसकुलं जीवत्यहो रावणः। धिक् धिक् छक्रजिता प्रबोधितवता किं कुम्भकर्णेन वा स्वर्गग्रामटिका विलुण्ठन वृथोक्षूणैर्किमेभिर्भुजैः। अत्र हि श्लोके भूयसा सर्वेषामप्येषां स्फुटमेव व्यञ्जकत्वं दृश्यते। तत्र मे यतरयः इत्यनेन सुप्सम्बन्धवचनानाम् अभिव्यञ्जकत्वं तत्राप्यसौ तापसः इत्यत्र तद्धितनिपातयोः अभिव्यञ्जकत्वं सोऽप्यत्रैव निहन्ति राक्षसकुलं जीवत्यहो रावणः इत्यत्र तिङ्कारकशक्तीनां धिक् छक्रजितम् इत्यादौ कृत्तद्धि समासोपसर्गाणां रसव्यञ्जकत्वं द्योत्यते येन प्रकृतः रसः प्रकृष्यते इति भावः। अनेकपदांशेन रसव्यञ्जकतायाः उदाहरणं विश्वनाथोऽपि स्वग्रन्थे प्रस्तौति तदपि उपस्थाप्यते। आहारे विरतिः समस्तविषयग्रामे निवृत्तिः परा नासाग्रे नयनं तदेतदपरं यच्चैकतानं मनः मौनं चेदमिदं च शून्यवधुना यद्विश्वमाभाति ते तद्ब्रूयाः सखी योगिनी किमसि भो किं वा वियोगिन्यसि। सखीं वीक्ष्य तत्सख्याः उक्तिरियं। हे सखी, आहारात् विरतिः वर्तते, कदापि किञ्चिदपि न खादसि, समस्तविषयसमूहादपि ते निवृत्तिः जाता, न कुत्रापि गच्छति, न किञ्चित् कर्तुं प्रवृत्ता भवसि। तदैव योगसाधना लीनसाधकवत् नासाग्रभागमेव सम्मुखमेव पश्यसि, मनः अन्यत्र कुत्रापि न प्रवर्तते। तत् अत्यन्तैकाग्रं त्वं मौनं भवसि। त्वत्कृते इदं विश्वं शून्यमेव आभाति। वद किं त्वं योगिनी अथवा वियोगिनी असि। अत्रापि आहारे इति विषय सप्तमी वर्तते। तेन च नायिका प्राणधारणोचितभोजनं कर्तुमपि नोत्कण्ठते इति व्यज्यते। मौनं चेदम् इत्यत्र इदं पदेन चेष्टादिद्वारा इंगितं न करोसि इति अभिव्यज्यते। आभादि इत्यत्र उपसर्गेण व्यङ्ग्यविशेषः व्यज्यते। पुनश्च रसव्यञ्जकता वर्णेन रचनया चापि भवति, किन्तु मम्मटाचार्यः एतयोः उदाहरणम् अधुना न प्रदर्शयति, यतो हि एतयोः प्रतिपादनम् अष्टमे उल्लासे भविष्यति। तत्र वर्णाधारितमाधुर्यादिगुणमहिम्ना रसः कथं व्यज्यते इति भवन्तः पठिष्यन्ति। तथैव रचनया अर्थात् घटनया रसः कथं प्रकृष्यते इत्यपि उदाहरणं भवन्तः अष्टमे उल्लासे एव पठिष्यन्ति। प्रबन्धेनापि रसः व्यज्यते, यथा रामायणे करुणरसः, महाभारते शान्तरसः। ध्वनिविस्तारः। इदानीं मम्मटः अत्र पर्यन्तं दर्शितानां भेदानां गणनां विधत्ते। भेदास्तदेकपञ्चाशत् अर्थात् ध्वनिकाव्यस्य 51 भेदाः जायन्ते। पूर्वं लक्षणामूलध्वनेः अर्थान्तरसंक्रमितवाच्य अत्यन्ततिरस्कृतवाच्यनामकौ द्वौ भेदौ, तदनु अभिधामूलध्वनेः असंलक्ष्यक्रमव्यङ्ग संलक्ष्यक्रमव्यङ्गनामकौ द्वौ भेदौ। तत्र असंलक्ष्यक्रमव्यङ्ग्यस्तु एकविधः एव, अपरश्च असंलक्ष्यक्रमव्यङ्ग्यः त्रिविधः। शब्दशक्त्युत्ध्वनिः, अर्थशक्त्युत्ध्वनिः, उभयशक्त्युत्ध्वनिः चेति। तत्र शब्दशक्त्युत्ध्वनिः अलङ्कारवस्तुभ्यां द्विविधः। अर्थशक्त्युत्ध्वनौ स्वतः सम्भविनः ध्वनेः चत्वारो भेदा, कवि प्रणोक्त सिद्ध ध्वनेः चत्वारो भेदा, कवि निबद्ध वक्त प्रणोक्त सिद्ध ध्वनेः चत्वारो भेदाः, उभय शक्त्युत्व ध्वनेः एकः भेदः। अत्र यदि संख्या योज्यते तदा लक्षणामूल ध्वनेः द्वौ भेदौ, रसादिध्वनेः एकः भेदः, संलक्ष्यक्रम ध्वनेः 15 भेदाः। संलक्ष्यक्रमध्वनेः इत्थं 15 भेदाः भवन्ति। शब्दशक्त्युत्थभेदस्य द्वौ, अर्थशक्त्युत्थभेदस्य स्वतः सम्भविनः चत्वारो भेदा, कवि प्रणोक्ति सिद्धस्य चत्वारो भेदा, कवि निबद्ध वक्तृ प्रणोक्ति सिद्धस्य चत्वारो भेदा, उभय शक्त्युत्थ सिद्धस्य एको भेद, आहत्य 15 भेदाः। संपूर्ण भेदाः 18 भवन्ति। उभय शक्त्युत्थ ध्वनिः केवलं वाक्ये एव भवति इति कारणात् अन्ये ये 17 भेदाः ते वाक्यवत् पदेपि भवन्ति, अतः 34 भेदाः जायन्ते। तदनु अर्थशक्त्युत्थ ध्वनेः प्रबन्धेपि विद्यमानात् तस्य भूयोपि 12 भेदाः भवन्ति, अतः 46 भेदाः जायन्ते। एतेषु उभयशक्त्युत्थ ध्वनेः
एको भेदः योज्यते तदा सप्तचत्वारिंशत् भेदाः भवन्ति। पुनश्च रसादिध्वनेः आधारभेदात् ये अधुना चत्वारो भेदाः दर्शिताः तेषां योगेन 150 भेदाः सिद्धाः। तदनन्तरं भूयोऽपि मम्मटः ध्वनिसङ्ख्यां विस्तारयति तेषां चान्यन्ययोजने अपि च शङ्करेण त्रिरूपेण सृष्ट्या चैकरूपया अर्थात् इमे ये 150 प्रकाराः गणिताः वर्तन्ते ते परस्परं यदा युज्यन्ते तदा एकाधिक षड्विंशतिमिता भेदाः जायन्ते। इमे शुद्धाः 50 भेदा यदा परस्परं मिलन्ति तदा संख्यायाम् एकाधिक षड्विंशतिमिताः भेदाः भवन्ति। तदनु प्रकारत्रय शङ्करस्य एक प्रकारक संसृष्ट्या च मेलनात् वेदखाब्धि व्यच्चन्द्राः भेदाः भवन्ति। एतेषु भेदेषु शुद्धा 150 भेदाः योज्यन्ते तदा सरेषु युगखेन्दवः भेदाः भवन्ति। इत्थमहो ध्वनिप्रपञ्चः इत्थं भवद्भिः दृष्टः ध्वनिविस्तारः। मम्मटः अन्योन्ययोजने कथं कथयति अर्थात् कोऽपि भेदः एकेन अन्येन भेदेनापि मिश्रितो भवितुमर्हति। यथा क्षणप्राघुणिका देवर जायया सुभग किमपि ते भणिता रोदिति गृहपश्चाद् भागबलभिः गृहे अनुनीयतां वराकी। हे देवर तव पत्न्या उत्सवे अतिथिरूपेण आगता कापि किंचित् अभद्रतया कथिता वर्तते येन दुखिता सा शून्ये स्थाने बलभिः गृहे रोदिति अतः सा त्वया अनुनीयतां प्रार्थिताम्। अत्रानुनयः रोदन निवर्तको व्यापारः तेन संभोगो व्यङ्ग्यः गृहपश्चाच्च भाग इत्यनेन विजनता द्योत्यते। अत्र अन्वयपदं किम उपभोगरूप अर्थान्तर संक्रमितत्वात् लक्षणामूलध्वनेः विषयो वर्तते अथवा असंलक्ष्य क्रमरीत्या रोदन निवर्तकः अनुनय एव वाच्यार्थ तस्माच्च उपभोगरूप वस्तु सूच्यते इति अभिधामूलध्वनि वर्तते इत्येवं विध संदेहात् संदेह संकरोऽस्ति। स्निग्ध श्यामल कांति लिप्त वियतो वेल्लद्वला घनाः वातासीकरिणः पयोद सुहृदाम् आनन्दके काः कलाः कामं सन्तु दृढं कठोर हृदयो रामोऽस्मि सर्वं सहे वैदेही तु कथं भविष्यति हा देवी धीरा भव। विरहिणो रामस्य उक्तिरियं स्निग्धा श्यामला अत्यंत कृष्णा या कांतिस्तया लिप्तं निबिडसबद्धं वियत आकाशं यही तथा भूताः तथा विलन्त्यो बकपङ्क्तितया बहुतरं शोभ्यन्त्यः सविलासं खेलन्त्यो वा बलाकाः बकपङ्क्तयः येषु तथा भूता घनाः मेघाः एव घनाः निबिडाः कामं यथेष्टं सन्तु तथा सीकरिणः अम्बुकरशालिनः तादृशाः वाताः अपि कामं सन्तु एवं पयोदः मेघः सुहृत् केका जनकाह्लादजनकतया मित्रं येषां तेषां केकापदसन्निधानात् मयूराणां कला अव्यक्त मधुराः आनन्दकेकाः आनन्दजन्या वाण्यः कामं सन्तु तावता मेनकापि हानिः कथं न क्षतिः उत्तेजन सामग्री विद्यमानत्वात् अपि एतदर्थम् आह। दृढ़म् अतिशयेन कठोर हृदयः अहं रामः सकल दुःख पात्रत्वेन प्रसिद्धः अस्मि अतएव सर्वम् उक्तोद्दीपकातिशयजनितं क्लेशं सहे। अत्र एतादृश दुःखजनक समाजेऽपि प्राणधारणात् आत्मनिक्यारो व्यङ्गः। वैदेही विदेह राजपुत्री सीता स्त्रीत्वात् सुकुमारतया दुःखा क्षमा कथं भविष्यति कथं जीविष्यति तज्जीवनं न संभाव्यते। हा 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 देवी धीरा भव धैर्यं कुरु। अत्र लिप्तेति पयोद सुहृदाम् इति पदयोः अत्यंत तिरस्कृत वाच्ययोः संसृष्टिः वर्तते। एताभ्यां च द्वाभ्यां पदाभ्यां सह रामोऽस्मि इत्यस्मिन् पदे अर्थान्तर संक्रमित वाच्यस्य अंगांगी भावेन संकरः तथा च रामपद लक्षणैक व्यञ्जनानुप्रवेशेन चार्थान्तर संक्रमित वाच्य रसध्वन्योः संकरः। इदानीं भवतां समेषां पुरस्तात् विषय संग्रहः क्रियते। मम्मटेन तावत् अस्य ध्वनेः यावन्तः भेदाः कृताः भवन्तस्तान् भेदान् पठितवन्तः। सर्वप्रथमं लक्षणामूलध्वनेः द्वौ भेदौ अर्थान्तर संक्रमितवाच्यध्वनिनामकः अत्यन्त तिरस्कृत वाच्यध्वनिनामकश्च। तदनन्तरम् अभिधामूलध्वनेः द्वौ भेदौ असंलक्ष्यक्रमव्यङ्ग्यध्वनिः संलक्ष्यक्रमव्यङ्ग्यध्वनिश्च। तत्र असंलक्ष्यक्रमव्यङ्ग्यध्वनिः यः वर्तते सः
एकधा एव वर्तते। संलक्ष्यक्रमव्यङ्ग्यध्वनिः यः वर्तते सः त्रिधा वर्तते। शब्दशक्त्युत्थभेदेन, अर्थशक्त्युत्थभेदेन, उभयशक्त्युत्थभेदेन। एतेषु यः प्रथमः शब्दशक्त्युत्थध्वनिः वर्तते सः अलङ्कारवस्तुभ्यां द्विविधः। पुनश्च यः अर्थशक्त्युत्थध्वनिः वर्तते सः द्वादशधा वर्तते। पुनश्च उभयशक्त्युत्थध्वनिः यः वर्तते सः एकधा एव। यदि संख्या निर्धार्यते चेत् 18 भेदाः सम्पद्यन्ते। तदनु इमे जे 18 भेदाः वर्तन्ते एतेषु यः उभयशक्त्युत्थध्वनिः वर्तते सः केवलं पदे एव भवति। अतः एनं विहाय ये भेदाः अवशिष्यन्ते ते 17 भेदाः। इमे 17 भेदाः पदे तु भवन्ति, वाक्येपि भवन्ति। उभयशक्त्युत्थध्वनिनामकः यः भेदः वर्तते सः केवलं वाक्ये एव भवति। अतः तस्य संख्या तत्रैव त्यज्यताम्। अवशिष्टाः ये भेदाः वर्तन्ते ते 17 संख्याकाः वर्तन्ते। इमे 17 संख्याकाः भेदाः वाक्ये भवन्ति तथैव पदेपि भवन्ति। वाक्यपदयोः कथं भवन्ति इति भवन्तः बहूनि उदाहरणानि तदर्थं पठितवन्तः। इत्थं 34 भेदाः अस्य ध्वनेः सम्पद्यन्ते। पुनः यः भेदः वर्तते अर्थशक्त्युत्थध्वनिः नामकः तस्यापि प्रबन्धे वर्तमानत्वात् 12 अन्येपि भेदाः जायन्ते। इत्थं 34 भेदेषु यदि इमे 12 भेदाः योज्यन्ते तदा 46 भेदाः जायन्ते। तदनन्तरं यः पूर्वं त्यक्तः भेदः वर्तते उभयशक्त्युत्थध्वनिनामकः सध्वनिः यदि अत्र योज्यते तर्हि 47 भेदाः सम्पद्यन्ते। पुनश्च यः असंलक्ष्यक्रमव्यङ्ग्यस्य भेदः वर्तते, एक एव भेदः वर्तते असंलक्ष्यक्रमव्यङ्ग्यध्वनिः, सः पूर्वं तु एकभेदेन प्रतिपादितः आसीत् रसादिध्वनिः असंलक्ष्यक्रमव्यङ्ग्यध्वनिः, किन्तु अयं रसादिध्वनिः आधारभेदेन चतुर्भेदवान् भवति। अतः यदि इमे 4 भेदाः रसादिध्वनेः योज्यन्ते तत्र 51 भेदाः अस्य ध्वनेः भवन्ति। यत्पर्यन्तं भवन्तः पठितवन्तः। तदनन्तरमपि प्रस्तूयमानपाठेन ये भेदाः ममटेन वर्णिताः तान् भेदानपि बृहद्रूपेण भवन्तः पठितवन्तः। धन्यवादः।